श्री हरि ओम श्री परमात्मने नमः। श्रीमद्भगवद गीता अथ द्वितीयोऽध्यायः। संजय उवाच तन्तथा कृपयाभीष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमास्वर्ग्यम् अकीर्तिर्करमर्जुन। क्लैब्यामास्गमः पार्थ नैतत्तो युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोष्टिष्टपरन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणै च मधुसूदन। ईश्वभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपि लोके। हत्वास्तकामास्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरा प्रदिग्धान्। न चैतदिद्मकर्तरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः। याने बहत्वा न जिजीविषामस्ते वस्थिता प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहत स्वभावः प्रेक्ष्यामि त्वां धर्मसमुद्धचेताः। यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमान् त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम्। अवाप्य भूमा वशपत्नमिर्दं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशो गुडाकेशः परन्तप न योत्सेति गोविन्दम् उक्त्वा तुष्ये बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तामिदं वचः। श्रीभगवानुवाच अशोश्चानं वशोश्चास्त्वं प्रज्ञवादंश्च भाषसे। गतासु न गतासूश्च नानुशोचन्ति पण्डिताः। न तेवाहं जातुनाशं न त्वं नेमे जनाधिपाः। न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन्ता देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यते। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदा। आगमापायिनो नित्यस्तं तितिच्छस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ। समदुःखसुखं धीरं स्वमृतत्वाय कल्पते। न सतो विद्यते भावो न भावो विद्यते सतः। उभयोरपि दृष्टान्तस्तोनयो तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततम्। विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्तैमे देहा नित्यसुक्ता शरीरिणाः। अनाशिनो प्रमेयस्य तस्मादोदस्सु भारत। ये एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम्। उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः। अजोऽस्नित्यं शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। एदा विनाशिनं नित्यं येनामजमव्ययम्। कथं स पुरुषं पार्थ कं घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णानि न्यन्यानि संयाति नवानि देहि।
नैनं छिद्यन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमदाढ्योऽयम् अक्लेद्योऽशोष्येव च नित्यः सर्वगतस्ताणुरचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अभिकार्योऽयमुच्यते तस्मादेवं विनीत्वैनं नानुशोचितुमर्हसि अथ चैनन्नित्यजात्यन्नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्मामृतस्य च तस्मात् परिहारार्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनानेव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् ददति तथैव चान्य आश्चर्यवत् चैनमन्यः शृणोति श्रोताप्येनं वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्युदृच्छन्यात् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ च त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययम् संभावितस्य चाकीर्तिर्मरणादतिरुच्यते भयाद्रणादुपरथं मंस्यन्ते तो महारथाः येषां च त्वं बहुमतो भूत्वा यस्यसि लाघवम् अवाच्यवादस्य बहून् वदिष्यन्ते तवाहिताः निन्दंस्तव सामर्थ्यं ततो दुःखं तरं नु किम् हतो वा प्राप्स्यसि स्वर्गे जित्वा वा वत्स्यसे मयम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखसमे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यसो नैवं पापमवाप्स्यसि येषा ते भीता सांख्ये बुद्धिर्योगे त्विमा शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रमणा स्वस्ति प्रत्यबाह्यो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहु शाखा ह्यनन्ताश्च बुद्धयो व्यवसायिना यामिमां पुष्पितं वाचं प्रवदन्त्या विपश्चितः वेदवादरतः पार्थ नान्यदस्तीति वादिनः कामात्मनं स्वर्गपरा जन्म कर्म फलप्रदां क्रियाविशेषबहुलं भोगैश्वर्यं गतिं प्रति भोगैश्वर्यप्रसक्तानं तया पहत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्य सत्त्वस्थो निर्योगक्षेमात्मवान् यावानर्थोदपाने सर्वत्र संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्याभिजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फलहेतुर्भुर्मा ते संगोस्तकर्मणि योगस्थ कुरु कर्माणि संगम त्यक्त्वा धनंजय सिद्ध सिद्धो समो भूत्वा समोत्तम योग उच्यते दूरेण ह्यवरं कर्म बुद्धि योगा धनंजय बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातिह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यसो योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणाः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यसि
तदा गन्तासि निर्वेदं श्रुतव्यश्च श्रुतस्य च श्रुतिभिः प्रतिपन्ना ते यदा थास्यति निश्चला समदा बचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधितस्य केशव स्थितधि किं प्रभाषेत किमासीत व्रजेत किं। श्रीभगवानुवाच प्रजाहाति यदा कामन् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मनास्तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेषु नुदिग्मनः सुखेषु विगतस्पृहः वीतरागभयक्रोधस्थितधीर्मुनिरुच्यते। यः सर्वत्र न विस्नेहस्तत्तत्प्राप्ते शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्वङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसा वज्रं रसोपेशे परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः। तानि सर्वाणि संयम्य युक्तासीत मत्परः वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसत्सङ्गत्सेषुपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यते। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवशविधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते। प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत् शान्तिरशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतं यन्मनो नो विधीयते तदस्य हरति प्राज्ञं वायुर्नावविवाम्बसि। तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यै जागृति संयमी। यस्यं जागृति भूतानि सा निशा पश्यतो मुनेः। आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय कामान्य सर्वान् पुमाश्चरति निःस्पृहः निर्ममो निरहंकार स शान्तिमधिगच्छति। एषा ब्राह्मिथिते पार्थ नैनं प्राप्ये विमुह्यति स्थित्वा श्यामन्तकालेऽपि ब्रह्मनिर्माणमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु।